भगवती श्रीराजराजेश्वरी श्रीविद्या गुरुणानुस्मृति यात् सदा श्रेयसे मातश्री त्रिपुरे परात्परतरे देवी त्रिलोकी महासौन्दर्यार्णवमन्थनोद्भवसुधा प्राचुर्यवरोज्ज्वलाम् उद्यतभानुसहस्रनूतनजपा पुष्पप्रभं ते वपुः त्वां देमे शिवतुल्यनिलयं ज्योतिर्मयं वाङ्मयम् उद्दाम काम परमार्थ सरोज षण्ड चंड द्युति द्युतिमुपासित षट प्रकाराम मोहद्वीपेन्द्र कदनोद्यत बोध सिंह लीला गुहां भगवतीं त्रिपुरां नमामि। अस्य प्रथमे कश्चित् स्पष्टं न आसीत्। जी स्वामी बिन्दुवक्तोर्मिमाला इत्यत्र क्वचित् स्वामी एकवारं पुनः टीकाया साहाय्येन अस्य किञ्चित् श्लोक संख्या प्रथमे श्लोके मङ्गलाचरणे क्षीरोदं पौर्णमासी। अच्छा, क्षीरोदं पौर्णमासी इत्यादि अद्य मया पुस्तकम् अधिगतं प्राप्तं। हाँ, मया प्राप्तं। स्पष्टं चेदं षष्ठपद्यस्य व्याख्यानासरे तन्त्रालोके प्रथममाह्निके आद्यस्पन्दस्वरूपः आद्यस्पन्दकार्यत्वात् तत्तत्स्वरूपः कर्णचक्रस्य ईशः पतिरहङ्काररूपः प्रभुः गणेशो प्रसिद्धः देवः इति व्याख्याकर्तुः व्याख्यानं वर्तते। अच्छा। दन्त्यास्यो दन्त्याः वर्णाः आस्यं यस्य सः आस्य भवन्त स्थानकत्वेन दन्त्यवर्णानाम् आस्य सम्बन्धित्वेन अस्य अस्यत्वारूपः देवपक्षे हस्तिमुखः दन्त्यावर्णाः स इत्यादिकं ललितुलसानां दन्ता ललितुलसानां दन्ता। अच्छा, देवपक्षे हस्तिमुखः। रुचि विसरलसत् बिन्दुवक्तो रुचीनां कान्तीनां विसरेण प्रसरेण लसन्तो ये बिन्दवः एव वक्त्रा उर्मयस्तासां मालायुक्तम्। माला आभरणम् इत्यत्र अभिप्रेतमासीत्। स्फारनादं प्रवृद्धघोषं सकृत् प्रथयति समुच्छलयति अत्र निस्तरङ्गम् इति स्फारनादम् इति रुचि विसरे इत्यादि रूपेण समुद्र साधारण विशेषणत्रयेण चिद्व्योमनः समुद्रत्वं व्यज्यते इति यावत् अस्माभिः रीत्युः अधीतम् एव। सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशा इत्यपि स्पष्टमासीत्। सख्यहानिरमुना हि सूयते, तो सूयते उत्पाद्यते। सख्यहानि हृदगुहायां संविदरूपात्मता तादात्म्य विभ्रम रूपस्य आत्मसख्यस्य हानिरुच्छेदः सूयते। तत्र प्रागुक्तम् अहन्ताद्वयं रहस्यागमे प्रदर्शितं पूर्णाहन्तात्मभावेन कृत्रिमाहन्तयावेन। सख्यहानिः ये द्वासुपर्णा सयुजा सखायाः सतीशा जी श्रूयते? जी जी जी। द्वासुपर्णा सयुजा सखाया समानं गच्छन् परिशस्व जाते पिप्पलं स्वादुवत्ति अन्नो नगन्नो बलेन भूया अन्यः अनश्नन्नन्योऽभिचाकशीति। अत्र सख्य अत्र वैदिके पक्षे जीवेशयोः सख्यभावः। अत्र तु कृत्रिमाहन्ता पराहन्ता इति अहन्ता द्वयोः सख्यभावः अमुना हि सूयते उत्पाद्यते। सख्यहानं नाम उभयोः यत् सख्यहानं भवति अर्थात् अद्वैतभावः अत्र अभिप्रेतम् अस्ति। पूर्णाहन्तात्मभावेन कृत्रिमाहन्तया विना आत्मानमात्मना साक्षात् यः पश्यति स पश्यति। अत्र उदाहरणं प्रस्तूयते। याहमित्युदितवाक् परा च सा ये षडत्व पितरौ इत्यपि धियः अस्माभिः
वर्णाकलापदं तत्त्वं मंत्रो भुवनमेव च इत्यर्धषडकं देवेशि भाति त्वयि चिदात्मनि। किन्तु अत्र रीत्या शिवदृष्टिरीत्या एकलस्य विमर्शस्यपि न भवति, केवलं प्रकाशस्यापि जगत्कारणत्वं न सिद्ध्यति। अतएव उभयोः सामरस्यम् अत्र अभिप्रेतं। तर्ह्येव तौ श्रद्धपितरौ श्रेये श्रिवौ इति महाकविः कथयति। इदानीं शक्तिनेत्र पठ्यतां परिणद्ध प्रथमः। शक्तिनेत्र परिणद्धमास्थितं पूर्णभामय पयोधिमन्थतां देवी तर्पण सुधाकलाश्रयं नहीं, ये तो हृदय। जातम जी महोदय। ये एक फले द्वे फले इति क्वचित् ये विभ्रमः आसीत्। वे फले। अच्छा। संगतिः न लगति स्म ह्यस्तने। हम्म। यः किलास स किलास हाँ ईश्वरः। हाँ हाँ जी जी। यः ईश्वरो जगत् सर्गात् प्राक् एकोऽद्वितीय एव आसीत् किल किलेति श्रुत्यादि प्रसिद्धौ स ईश्वरः किलासः किलासपदवाच्यः। तथा च ओ किलासस्य अयं निवासः कैलास इति लोके कैलासपदं कैलास प्रसिद्धः। प्रसिद्धि। वाह। अस्य अपरापि व्युत्पत्तिः दीयते। के जले लसति यस्य प्रतिबिम्बः पर्वतस्य स अच्छा। कैलासः। ओ कैलासः। हे जननी यत्र यस्मिन् शक्तिरूपस्य कैलासस्य ख्यातसत्त्वललितोर्ध्वमूर्धनि ख्यातं शक्तिरूपे तत्त्वे शास्त्रप्रसिद्धं यत् प्रधानीभूतं यमस्थानापन्नं शुभ्रं सत्त्वं तेन लुलितो विच्छुरितो व्याप्तो यः सत्त्वप्रधान्येन ऊर्ध्वम् उन्नतः मूर्धा शृङ्गं तस्मिन् प्रत्यहं नित्यं तिष्ठति स ईश्वराधिष्ठितः सत्त्ववपुः सत्त्वप्रधानस्त्वो प्रधानस्त्वमेव शिष्यो ईश्वरस्य यः अद्रिः कैलासाख्यपर्वतः तद्रूपाः। तत्र हिमादि अन्वयात् श्वेतवर्णात् वा अस्य सत्त्वप्रधानत्वम् एव तावत् जी। भङ्ग्या सूच्यते। एतावत् द्वितीये तद्धितं तव बहिर्विजृम्भणं यः अस्माभिः पठितं प्रथमः। जी। ये केचन एव श्लोकाः एवं क्लिष्टाः सन्ति। एवं। अच्छा, कुहु कुर्वती किल कुहु प्रतीयते इत्यपि ओहो जी जी। स्पष्टमासीत्। कालमद्यतनमत्तु मीहते अनेन विदुषा अत्ताचराचरणग्रहणात् इति जी लिखितम्। जी जी। सूत्रं प्रवृत्तं ब्रह्मसूत्रम् एवं। इति शाक्ताः ब्रह्मसूत्रम् इति स्थाने भिक्षुसूत्रम् इति इच्छन्ति। जी जी। भिक्षुसूत्रं प्रवृत्तम् इति ध्येयम्। अथेदानीं मातृमेयम् इति मानात्मिका सर्वापि विकल्परूपा विद्याबुद्धिश्चितिः शक्तिकृता तां मातृमेयादिसमारोपेण कलुषयन्ती उन्मिषति तया विकल्पधिया कलुषीकृतं तु चिति शक्तिस्वरूपं स्वात्मत्वेन ज्ञातवन्तः पुरुषस्य मोक्षः इति इमं तन्त्रागमसम्मतमर्थम् उपन्यस्यन् चितिशक्तिरूपां मतां स्तौति। यद्यपि अस्माभिः कस्य विदुषो न मुक्तता अर्थात सर्वेषां मुक्तता भवति एव। द्वितीयम् जी। अनुसरामः। अक्रम क्रम विमर्श लक्षणं या क्रमाक्रममयी क्रमाक्रमम् अक्रमं शिवमवेक्ष मध्यगं त्वां च सत्कुलमिदं तवानहम्। ये मातृमेयमिति हो तज्जातं किम्? हाँ ह्यः आरब्ध आसीत्। अच्छा अच्छा। द्वितीयः किं पटलम् अस्ति किं कीदृशी व्यवस्था वर्तते? द्वितीय विमर्शः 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 विमर्शे द्वितीय श्लोकः। क्रम विमर्श लक्षणम् या क्रमाक्रममयी क्रमाक्रमम् अक्रमं शिवमवेक्ष मध्यगं तां सत्कुलमिदं तवाननम्। श्लोक संख्या किमस्ति? चतुर्विंशति 24 चतुस्त्रिंशत् विंशति 24 चतुर्विंशति। पूर्णम् अस्मिन् PDF मध्ये 68 पेज् संख्या। जातं प्राप्तं क्या कहते हैं वो चार्ज का
तां च शक्तिं निमित्तत्वेन अवेक्ष्य तस्या आननं स्वानुरूपकार्यकरणाय इतरगुणाौ अभिभूय प्राधान्येन उद्रिक्तं गुणरूपं कर्तृदं मातृमेयमितिमानरूपैः सदवस्थितं कुलं विश्वं सृजतीति तन्त्रागमसिद्धान्तम् अनुवदन् माहात्म्यप्रख्यापनेन शक्तिं स्तौति। अक्रमक्रमविमर्शलक्षणं या क्रमाक्रममयी क्रमाक्रमम् अक्रमं शिवमवीक्षमध्यगं त्वां च सत्कुलमिदं तवाननम् त्वां च आननम् आननं भगवत्याः सत्कुलं तव आननं मुखम् इति अत्र विशिंशति। अक्रम विमर्शलक्षणं या क्रमाक्रममयी क्रमाक्रमम् अक्रमं शिवमवेक्ष्य मध्यगं त्वां च सत्कुलमिदं तवाननम्। अस्य अन्वयः तु स्पष्टं है। या क्रमाक्रममयी पराशक्ति अक्रम क्रमविलक्षणं क्रमाक्रमम् अक्रमं स्वमध्यगं शिवं निमित्तत्वेन अवेक्ष्य सृजति तां त्वाम् अवेक्ष्य च तवाननमिदं मातृमेयमितिमानरूपैः सत्कुलं सृजति भोजनम्। अत्र आनन शब्दस्य उद्रिक्त गुणेः प्राधान्येन आननत्वोपराचारात् प्रयोगः। आननं मुखम् एव तावत् स्यात् तर्हि अन्वयः सुष्ठु भवति। साम्प्रतं शिवतत्त्वमेव संविद्रूपम् एकं वेदम् तस्यैव तु अनादिभावरूपयाः मायया विवर्तभूतानि कल्पितानि वेद्यानि एवं च वेद्यवेदकयोर्वस्तुगत्या ऐक्यम् इति वेद्य वेदक विभेद कल्पना दक्षया मायया देशकालगतक्रमभेदेन क्रमवत् कार्यकरण संघातोपहितत्वेन सर्वगस्यापि शिवस्य यानुता मयि स्थिता या च अन्यान् अनपेक्ष सर्वा भावकस्यापि शिवस्य चक्षुरादि इंद्रिय सापेक्ष अनुता मयि स्थिता तां सर्वगचित शक्ति स्वरूपस्य मयि मदभेदेन आविर्भावनया जहि इति प्रार्थ्यते। स्पष्टं जातम्? जी वेद्यक विभेद दक्षया मायया क्रमवदङ्गगामिनी या स्थिताम्ब बहिरक्षकाङ्क्षिणी तां जहि त्वमनुतां मयि स्थिताम्। अत्र शिवस्य बहिर्भावनया यः बहिर्मुखता हेतुः अणुता भवति अर्थात् आणवं मलं भवति। आणवं मलं भवति बन्धहेतुः येन किञ्चित् स्वातन्त्र्येऽपि बोधेऽपि अस्वातन्त्र्यं भवति अस्वातन्त्र्येऽपि बोधः भवति। एवं वेदाः मयि आणवमलं यत् वर्तते तं जहि प्रमार्जय दूरीकुरु इति यत्र अनेन प्रार्थ्यते। वेद्यवेदक विभेदक्षया मायया क्रमवदङ्गगामिनी कीदृशया मायया या वेद्यवेदक विभेदं दक्षया वेद्यवेदक विभेदं जनयति कल्पयितुं दक्षा अतीव निपुणा पठीयसी तया मायया पुनः कीदृश्या क्रमवदङ्गगामिन्याः क्रमवत् अर्थात क्रमवत् अत्र अस्मिन् प्रसंगे तांत्रिक प्रसंगे तो क्रमः भविष्यति शिवशक्ति सदाशिव ईश्वर शुद्ध विद्या और माया नियति राग काल कला अविद्या और प्रकृति पुरुषः प्रकृति पुनः किं भवति बुद्धिमन अहंकारः कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचतन्मात्रा पंचमहाभूतानि इत्यादि रीत्या यह माया क्रमवदङ्गगामिनी यास्ता ये माया अधः तत्वानि सन्ति तासु या माया एतावता माया एव तावत् परिभाष्यति व्याख्यायते। या स्थिता अम्ब अत्र मातुः चित्शक्तिरूपिण्याः माया तत्वेन
तत्र भ्रमः माभूत् इति जी तत्र अम्ब इत्यनेन खट्त्रिंशत्तत्त्वात्मिका भगवती पृथक्तया अत्र जी वर्णिता। या स्थिताम्ब बहिरक्षकांक्षिणी बहिरक्षकांक्षिणी तां जहि त्वमणुतां मयि स्थितां हे अम्ब या मायया अर्थात् मायाधः तत्त्वेषु या वृत्तिः बहिः प्रसरात्मिका वृत्तिः अणु आणवमल मलवशात् तम् आणवमलं मयि स्थितम् आणवमलं जहि यथा बिम्बस्य बालकस्य स्नानादिविधौ माता एव तस्य कायिकं मलं प्रक्षालयति जी एवं माता अत्र प्रार्थ्यते। जी मम मायामलं दूरीकुरु इति सम्प्रार्थ्य इदानीं मायेयं मलं भवति भिन्नवेद्य प्रथात्मकम्। यथा आणवमलं बहिप्रसर हेतुः भवति और तद्वत् कर्म यद् विविधवासनात्मकं मायया सह कृतानुभावया वृत्तिभिस्तव विलाप्यते तद् ते विभानु रुचिभिर्यथा तमः। तो अत्र ये कथयति अस्य व्याख्याकारः केचन मिश्रमहाभागाः सन्ति। भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। तो अत्र कर्म यद् विविधवासनात्मकं मायया सह कृतानुभावः कार्मिकं बलं भवति कार्मकं बलं भवति रुद्रसम्बन्धी कार्मकं बलं भवति शुभाशुभवासनामयत्वम्। जनेषु पुण्यम् एव तावत् स्यात् किम् उपनिषदापि एवं नैनं कृता कृतौ तपता नैनं कृता कृते तपतः मुखान् नीलं नवेति चक्रुः नैनं कृता कृते तपतः किमहं साधुनाकरवं किमहं साधुना करवम्। तो येन हेतुना येन आत्मज्ञ ये आत्मनिष्ठा विधुराः ये सन्ति तेषाम् एवं विधाः कल्पना भवति। आत्मज्ञास्तु नैनं कृता कृते तपतः मुखान् नीलं नवेति चक्रुः तद्वत् आगमिकेषु कार्मिकं मलम् इति मन्यते। कार्मिकमलं शुभाशुभवासनामयत्वं भवति। अस्य कार्मिकमलमोचनाय अपि आचमनं क्रियते। यावत् येषां मलानां सम्यक् प्रक्षालनं न भवति आचमनादिविधौ तावत् श्रीचक्रे अर्चनायाम् अधिकारः न भवति। यद्वा अर्चनायाः अनन्तरं वा क्रियते। कार्मिकमलमोचनार्थं सूक्ष्मदेहं परिशोधयामि जुहोमि कारणदेहं परिशोधयामि जुहोमि स्वाहा एवं भवति। जी जी भिद्यते हृदयग्रन्थिरित्यत्र ग्रन्थिपदेन अविद्यारूपा माया गृह्यते। वृत्तिभिस्तव विलाप्यते हि यत् ते विभानु रुचिभिर्यथा तमः। हे भगवती हे पराम्बिका तव वृत्तिभिः तत् अनुभावः कथं विलाप्यते यथा भानुरुचिभिः तमः विलाप्यते। भानु सूर्यस्य रश्मिभिः यथा अंधकारः अपगच्छति तथैव भवत्या वृत्तिभिः यदि विविधवासनात्मकं या मायेयं कार्मिकं मलं भवति अणुमाया तत्सर्वम् अपगच्छति। चिन्मयी कृतमतोक्षदृश्यया गुह्ययाम्ब विपरीतचर्यया लभ्यते समरसी कृताखिल द्वैतवृत्ति तव स्मरं द्वैतं भिन्नवेद्य प्रथात्मकं यः भवति मायेयं मलं भिन्नवेद्य तत् तव द्वैतवृत्तिः घस्मरः अर्थात् तं द्वैतवृत्तिं भक्षयति। द्वैतस्य या वृत्तिः द्वैत अन्यथा द्वैतस्तु नाम अस्य तु सातत्यं भवति। प्रपञ्चो हि नाम पचि विस्तारे इति धातुः सततं संसरति संसरणशीलत्वात् चिन्मयी कृतम् अक्षदृष्ट्या चाक्षुष प्रत्यक्ष गोचरया गुह्यया फल अपरिज्ञानात् गुप्तया विपरीतचर्यया लोक विपरीताचरणेन
और विपरीतचर्यया चिन्मयी कृतमतोक्षदृश्यया गुह्ययाम्ब विपरीतचर्यया लभ्यते समरसी कृता अखिल द्वैत वृत्ति तव घस्मरम वपु तव घस्मरम द्वैत वृत्ति घस्मरम वपु द्वैत वृत्तिम आत्मसात कुरु आत्मसात जी आत्मसात कर्तुम या तव वपुः सव तव वपुः कि कथं दृश्यते चिन्मयी कृतम अथोक्ष दृश्यया कथं लभ्यते यत् गुह्यया एकस्तु वृत्तिभिर्मायया सहितस्य कर्मणो विलाप्यत्वात् अक्षदृश्यया चाक्षुष प्रत्यक्षगोचरया गुह्यया फल अपरिज्ञानात् गुप्तया एक काचित् गुप्त वृत्तिः भवति तत्र रहस्यागमेभ्यः एव ज्ञातुं शक्यते गुह्ययाम्ब विपरीतचर्यया अत्र विपरीतचर्यया मन्मते तु विपरीतचर्या यथा पराञ्चिखाणि व्यतृणीत् स्वयंभू भवति जी कश्चित् धीरः आत्मानमेक्षत् आवृतचक्षुरमृतत्वमिच्छन् कर्णेन्द्रिय कर्णेन्द्रिय कर्णेभ्यः विषयेन्द्रिय संयोगात् ततः वृत्तिं प्रविलाप्य कर्णेषु कर्णात् बहिष्कर्णेषु अंतःकरणे अंतःकरणे प्रतिबिंब चैतन्ये तथा बिंब चैतन्ये एवं विपरीतचर्या मम्मते तु एवं भवति गुह्यत्वात् नाम ये तत्र द्वैतं न भवति स्वयमेव आत्मानमेव स्वयं आत्मानमेव किं भवति प्रश्नोपनिषदि किं वा शान्तो दान्तो भरतस्थितिक्षु श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानमनुपश्येत जी आत्मन्येव आत्मानमनुपश्येत अर्थात तत्र अन्यः कोऽपि कस्यापि अन्यस्य साहाय्यं तत्र न भवितव्यम् अतएव विपरीतचर्यास्य ममते एवं किन्तु टीका व्याख्याकारेण लोकविपरीताचरणेन आगम वाममार्गपदव्यपदेशेन न काञ्चन परिहरे तद्वृतम् यद्वात्र विपरीतचर्या अस्य भवति शिवशक्त्योः सहस्रारे यत् भवति सामरस्यं भाव्यते तस्यैव विपरीतचर्या विपरीतकरणी एका मुद्रापि भवति योगशास्त्रे तया वा केन कयाचित् अन्यतमया रीत्या किं करणीयं परमकारणरूपास्तु तासाम् ऊर्ध्वे पदे समस्तथा हि करणलक्षणशक्तिसमाश्रयचिदाकाशादुपरि अंडत्रयं वर्तते प्रकृत्यंड मायीय अंड शक्त्यंडः एतच्च अंडत्रयमूर्ध्वाधरभावेन समवस्थितम् अर्थात शक्त्यंडः तदुपरि मायीयः तदुपरि प्रकृत्यंडः एवं समवस्थितः तत्र च कार्यकारणाभ्याम् अनुपहिता एव शक्तिः प्रकृतिरूपेण मायारूपेण शक्तिरूपेण यथा यदं तिष्ठति इति आगमशास्त्रसिद्धान्तं विवृण्वन् पराशक्तिं स्तौति इदानीम् अग्रे एतेषां मायीय कार्म और प्रकृति और शाक्ताण्डानां विवरणं भवति घस्मरम् इत्यस्य कः अर्थः स्वामी पद घस्मरं नाम अत्तुंशीलमस्य घसलिरि आदेशः भवति अधभक्षणे इत्यस्य द्वैतवृत्ति घस्मरम् घस्मरः अत्ता घस्मरः घसलिरि आदेशः भवति अधभक्षणे द्वैतवृत्तिम् अश्नाति अत्ताचराचर ग्रहणाति सूत्रम् अपि वर्तते अनेन सूत्रितं पुरापि याश्चरन्ति तव केचिदात्मके शक्तयः करणलक्षणाः शिवे मुक्तबाह्यपदजृम्भणोद्यमाः त्वं हि तिष्ठसि तदूर्ध्वगे पथि तव करणलक्षणाः या शक्तयः चिदात्मके खे आकाशे चरन्ति कीदृशा शक्तया मुक्तबाह्यपदजृम्भणोद्यमा बाह्यपदं मोचयितुं या जृम्भणा उद्यमाः तन्त्रेषु अस्य उद्यमो अन्तःपरिस्पन्द इति कथ्यते अस्य नाम अन्तःपरिस्पन्द एव अत्र उद्यमः भवति कश्चित् आयासः कायिकं वाचिकं वा आयासः उद्यमः न भवति त्वं हि तिष्ठसि तदूर्ध्वगे पथि हे ऊर्ध्वं गन्तुं शीलमस्येति ऊर्ध्वगा त्वं हि ऊर्ध्वगे तस्मिन् पथे त्वं हि तिष्ठसि त्वमेव तिष्ठति
अर्थात येषां करणलक्षणा सूक्ष्मशरीरूपहिता शक्तया मुक्तबाह्यपदजृम्भणोद्यमा मुक्तः त्यक्तः करणलक्षणशक्तिसमाश्रयचिदाकाशापेक्षया बाह्ये पदे ब्रह्माण्डान्तरवर्तिजृम्भणस्य उल्लासस्य उद्यमः प्रयत्नो याभिः तास्तथोक्ताः चिदात्मके रूपे खे आकाशे चरन्ति। या तव करणलक्षणाः शक्तयः सन्ति ता चिदात्मके आकाशे चरन्ति मुक्त बाह्यपद जृम्भणोद्यमा। यदि बाह्यपदे येषां प्रसरः न भवति तो इमे हि अन्तः परिस्पन्दवत्यः सत्याः तिष्ठसि त्वयि एकाकारा भूत्वा और ऊर्ध्वगे एका त्वमेव आसाम् अधिष्ठात्रीत्वेन त्वमेव एका भगवती ऊर्ध्वम् अण्डत्रयात् ऊर्ध्वं त्वमेव एकला तिष्ठसि इति अस्य आशयः वर्तते। अथ साम्प्रतम् अकचटतपयाद्यैः सप्तभिर्वर्णवर्गैः विरचितमुखबाहोपादमध्याख्यरत्का अकारादि वर्ग सप्त विरचित विग्रह शारदा समस्तं पदवाक्यात्मकं वाङ्मयं सप्तधा वमन्तीं वान्तया सह शब्दार्थो भयरूपा वाचा स्वाश्रितान् स्वभक्तान् तादृश वाक्प्रयोक्तॄन् परम शिवं शान्तमुखं चिद्व्योमात्मकं प्रापयति न तु अपरम शिवम्। अस्यैव विस्तरः अस्मिन् टीकायां वर्तते। अद्वैतं केचित् इच्छन्ति द्वैतमिच्छन्ति चापरे मम तत्त्वं न जानन्ति द्वैताद्वैत विवर्जितम् इत्येतद् आगमसिद्धान्तम् उपन्यस्य महाकालीं शारदारूपतया स्तौति। इदानीं भगवतीमेव आद्यां शारदारूपतया इदानीं स्तूयते। सप्तधा वमसि या त्वमीश्वरी व्योमशान्तमुखचिद्गुणास्पदम् आश्रितान् नयसि न परं शिवद्वन्द्वया द्वयपदातिलङ्घिनी। हे ईश्वरी या तुम अद्वयपदातिलङ्घिनी अपि द्वैताद्वैतवर्जिता अपि अवर्गादि यवर्गान्त वर्गसप्तक विग्रह समस्तं वाङ्मयं सप्तधा वमसि। वमनं नाम सृजनं सृष्टिरेव। सात्वम् आश्रितान् स्वभक्तान् शान्तमुखं द्वैतक्षोभवर्जितं चिद्गुणास्पदं चिद्गुणाश्रयीभूतं व्योम अद्वयं परमशिवाख्यं द्वन्द्वया शब्दार्थो भयरूपया वाचा प्रयुक्तया संस्कृतया प्रयोक्त्रीन् नयसि अपरं शिवं च नयसि इति योजना। स्पष्टं? जी। अथ इदानीं परा वाङ् मूलचक्रस्था पश्यन्ती नाभिसंस्थिता हृदिस्था मध्यमा ज्ञेया वैखरी कंठदेशगा इति एतासां वाग्देवता वाग्भेदानां स्थानानि उद्दिश्य भगवती स्तूयते। या प्रमातरिनिषेदुषी परा प्रत्यगात्मनि विमर्श विग्रह वागियं त्रिविध भावभासिता त्वां च वक्ति किमुतां वैखरी। चतुर्विधासु वाक्षु परा पश्यन्त्योर विमर्श विग्रहयोर परशक्त्यवभासक रूपं तदविधायकं मध्यमा वैखर्योस्तु वाच्यवाचक भावेन तदविधायकं अविधायकत्वं मध्यमायापि स्फुटरूपायाः वाचक भावेन अविधायकत्वादिति रीत्या परशक्ते सर्वशब्दाविधेयत्वम्। परशक्ति मोहित जी आगता। जी स्वामी पाद श्रीचरणेषु प्रणामः। नारायण नारायण। परशक्तिः सर्वशब्दाभिधेयत्वं किञ्चित् चिद्रूपायाः परशक्तिः सर्वकारणत्वेन सर्वात्मकत्वादपि सर्वशब्दाभिधेयत्वं परावाचो ज्ञानरूपं तु ये स्पष्टं भवति न वा? जी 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 यत्र क्वापि अवष्टम्भा भवति तत्र द्रष्टव्यम्। परावाचो ज्ञानरूपं तु वायोरणूनां ज्ञानस्य शब्दत्वापत्तिरिष्यते। भवता ये अत्र प्रदर्शयितुं शक्यते? जी स्वामी वायोरणूनां ज्ञान शब्दत्वापत्तिरिष्यते। अथायमान्तरो ज्ञातः सूक्ष्मभागात्मनि वायोरणूनां ज्ञान वृत्तये स्वस्य रूपस्य
शब्दत्वेन विवर्तते ज्ञानस्य परिणामोऽयम् इति आम्नाय विदो विदुः। वाक्यमध्ये भर्तृहरि वाक्यम् अत्र शब्दस्य परिणामोऽयम् इति आम्नाय विदो विदुः। शब्दत्वापत्तिरिष्यते अथाय मन्तरो ज्ञात्वा अतः वायुवरुणानां ज्ञानस्य शब्दत्वापत्तिरिष्यते तु श्लोकार्धम् एव। अथाय मन्तरो ज्ञात्वा सूक्ष्मभागात्मना स्थितः वृत्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते ज्ञानस्य परिणामोऽयम् इत्याम्नाय विदो विदुः इति स्पष्टं भवतां कृते। साम्प्रतम् अच्च लोके गृहीतसंकेतया गृहीतवाच्यवाचक भावरूप संबंधवत्या वैखर्या वाच्यत्वा विधायकत्वम् इति भावः। साम्प्रतं नादबिन्दुलिपिरूपैः त्रिधा भिन्नानां गिरां सृष्टिस्थितिसंहृतिधामस्य ऊर्ध्वगविमर्शोद्भूतत्वेन ऊर्ध्वगविमर्शसाकरशीकरत्वं सृष्टिस्थितिसंघात संगतिधामसु स्थितानां तासां त्रिश्रेणामपि गिरां विमर्शशक्त्यधः स्थितं च अर्थादायातं सुखप्रतिपत्तये शब्दतो अनुवदन् ईश शक्तिं महाकालिकां स्तौति। नादबिन्दु लिपिविग्रह गिरस्त्रिस्र ऊर्ध्वगविमर्शसीकराः संहृतिस्थितिविमर्शधामसु संहृतिस्थितिविसृष्टिधामसु व्याहृतास्त्वदथ ईशवल्लभे। त्रिधा विमर्श सीकरा अर्थ विमर्श महासिंधोः सीकरात्मका यतो हि क्वचिदस्याः परमं जगाम वेदे लिखितं क्वचिदस्याः यद्वाग् वदन्त्यविचेतनानि राष्ट्रीयदेवानां निशसादमन्द्रा चतस्र ऊर्जं दुदेहे पयांसि क्वचिदस्याः परमं जगाम अस्य कोऽपि अस्य वागाम्बुधेः परं पारं प्राप्तुं न शक्नोति। तर्ह्येव ऊर्ध्वग विमर्शसीकराः विमर्शसीकराः नाम विमर्श बिन्दुः पृषतैः यत्किमपि वक्तव्यं भवति नाद बिन्दु लिपि इत्यादि विग्रहात्मकः यत्किमपि भुवि विद्यते तत् सर्वं सीकरमात्रं सृष्टिस्थिति विसृष्टिधामसु व्याहृतास्त्वदध ईशवल्लभे। त्वदधः तत्सर्वं त्वदधः व्याहृताः संगृति धामे स्थिति और विशिष्ट धामसु यत्किमपि ये विमर्श सीकर कल्पाः नाद बिंदु लिपि विग्रहात्मिका त्रिधा यत्किमपि वाक् वर्तते वक्तव्यं वर्तते अभिव्यक्तः शब्दः वर्तते तत् त्रिषु धामसु यत्किमपि व्याह्रियते व्याहृतास्त्वदधः ईशवल्लभे तत्सर्वं त्वत्तः अधः वर्तीय त्वयि मूलात्मिकायाः परावाची एव अधिष्ठात्रित्वेन येषां पश्यन्ति मध्यमा विखरी इत्यादि रूपेण विकासः भवति येषाम् अभिव्यक्तिः भवति। प्रपंचसारे प्रथमे पदे सा तत्त्वसंज्ञा चिन्मात्रा ज्योतिषः सन्निधे स्थला विचकीर्षुर्घनीभूता क्वचिदप्येति बिन्दुतां कालेन भिद्यमानस्तु सबिन्दुवतिन्द्रधा स्थूलसूक्ष्मपरत्वेन तस्य त्रैविध्यमिष्यते सबिन्दुनादबीजत्वभेदेन च निगद्यते तद्विस्तारप्रकारोऽयं यथा वक्ष्यामि साम्प्रतम्। प्रपंचसारे भगवत्याः सकाशात् नादबिन्दोः प्रसरः कथं भवति इति अस्य स्पष्टं वर्तते। ज्योतिरूप शिवसन्निधा चिन्मात्रा शक्तिरूपा प्रकृति विकृता घनीभूता बिन्दुः बिन्दोश्च बिन्दुनाद बीज भेदेन कला भेदेन अवस्था भेदेन च रूपत्रयम् बिन्दुरेव त्रिधा विभजति। ये येषां कुलपति महाभागानां तद्दिनं यत् पत्रम् आसीत् कुलपति महाभागानां शारदा तिलकरीत्या शारदा तिलकदृशा तत्र अस्य अतीव निपुणं
प्रतिपादनं वर्तते। जी शारदातिलके प्रथमपटले तु एतावता स्पष्टं। जी जी स्पष्ट। पुनः व्याख्येयं वा? नहीं नहीं नहीं। एका एव भगवती नाद बिंदु लिपि इति त्रिधा भेदं आकृतिं स्वीकरोति। सा एव तस्य ऊर्ध्वग विमर्शशीकराः अर्थात् वागाम्बुधे विमर्श महाम्बुधेः सीकरमात्राणि एतानि नादबिन्दुलिपि विग्रहादिकं संगृति स्थिति विशिष्ट धामसु यद्व्याहर्यते यत्किमपि उच्चार्यते अभिव्यज्यते त्वदधः ईशवल्लभे तत्सर्वं त्वयि शीकर शीकर इति किं भवति? बिंदु सीकर बिन्दवः कण बिन्दवः बिंदुकण बिन्दवः बिंदुकण सीकरः यदा जलस्तुहिनकणाः जलस्य काञ्चित् लघुभूतानि कणानि तत्रयं क्रमः शारदापटलरीत्यास्य क्रमः सच्चिदानन्दविभवात् सकलात् परमेश्वरात् आसीत् शक्तिः ततो नादः नादाद् बिन्दुसमुद्भवः अस्यैव अनुवादः अत्र क्रियते। सकलात् परमेश्वरी नादाद् बिन्दो बिन्दोः नादो बीजमिति त्रयं तत्र प्रथमस्य नादोः नादबिन्दुबीजरूपाणि त्रीणि कार्याणि भवन्ति। तत्र प्रथमस्य बिन्दोः कारणे यद्यपि पूर्वोक्तग्रन्थद्वये मतभेदाः तथापि कार्ये नादबिन्दुबीजरूपे मतैक्यमेव। नादबिन्दुकारणम् अग्रे अस्मिन् वयम् अध्येष्यामः मातृकाचक्रविवेके नादः बिन्दुकारणम् इति भारतीयानां व्यवहारः। भारतीयाः प्रायशः आर्षप्रमाणम् इच्छन्ति, अतएव नादः बिन्दुकारणम् नादः बिन्दुकारणम् और अर्थात ये आदौ शाब्दी सृष्टिर्भवति अर्थी सृष्टिः वा इत्यत्र मीमांसायां भारतीयाः सर्वादौ नादम् इच्छन्ति। जी एवस्य अभिप्रायः। स्पष्टं? जी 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 अच्छा, अस्य व्याख्यायां किञ्चित् नादबिन्दुलिपिविग्रहः इत्यत्र येन क्रमेण त्रयाणाम् उपन्यासस्तेनैव क्रमेण संहृतिस्थितिविशिष्टिधामसु इत्यत्र न तेषां सम्बन्धः। अच्छा, समासे यथासङ्ख्यमन्वयस्य लोके दृष्टत्वात्। अच्छा, सृष्टिधामसु अत्र तु व्युत्क्रमः वर्तते। सृष्टिस्थितिविशिष्टिधामसु संहृतिस्थितिविशिष्टधामसु अर्थात ये नादे समासे यथासङ्ख्यमन्वयस्य लोके दृष्टत्वात्। समासे यथासङ्ख्यमन्वयः न भवति। समासे समस्तपदी विक्रमः अपि भवितुं शक्नोति। आद्यन्तसूत्रे अजाविधनौ देवदत्तयज्ञदत्तौ न ज्ञायते कस्याजाधनं कस्यावयः। तत्र योग्यताबलात् नादस्य स्थितिधाम्ना सम्बन्धः न तु विशिष्टिधाम्ना। विशिष्टोत्तरस्थितिकाले चितिशक्तेः सत्र जीवरूपेण प्रवेशस्य उपनिषत्सु वर्णितत्वात् जीवेन आत्मना प्रविशानीति उपनिषत्सु तदुक्तं तत्सृष्ट्वा तदेवानुप्राविशत् इति बृहदारण्यके। नापि संहृतिधाम्ना नादस्य सम्बन्धः तदानीं बिन्दुरूपेण ईश्वरस्य सत्ताया उपनिषत्सु स्वीकारात्। तदानीं कार्यकारणयोरभावेन तदुपहितस्य जीवस्याप्यभावात् अतएव बिन्दुरूपस्य ईश्वरस्य संहृतिधाम्नैव सम्बन्धः न स्थितिविशिष्टिधामभ्यां शक्तिसामरस्योपेतस्य ईश्वरस्य संहृतिकाले एव सम्भवात्। शक्तिविशिष्टयोस्तु शक्तेः रुद्रशक्तित्वात् विगृतत्वात् च परिशेष्यात् च लिपिरूपस्य बीजस्य विशिष्टिधाम्ना साकं सम्बन्धः भूतानामेव जगदुपादानत्वेन विशिष्टिकाले स्थितिसम्भवात्। न तु संहृतिस्थितिधाम्नो तेषां सम्बन्धः भवति संहृतिकाले असत्वात् विशिष्टिकाले कार्यकारेण विगृतत्वात्। एवं च अयं श्लोकः
तो अर्थात ये नाद बिंदु लिपि विग्रह नाद बिंदु बीजानां सृष्टि स्थिति संहार इति क्रमेणैव येषाम् अन्वयः स्यात् इति नियमः नास्ति। येषां व्युत्क्रमेणैव अन्वयः भवति। तत् यथाक्रमं सृष्टि संहृति विशिष्टि धामसु स्थिता ऊर्ध्वग विमर्श सीकरा एभ्यो धामभ्य ऊर्ध्वगो यो विमर्शः शक्ति रूपस्तत्कार्यत्वेन तस्य शीकराः जलकणा इव तिस्रो गिरः गिरन्ति गिरः सन्ति। तिस्रो गिरः मध्यमा पश्यन्ति मध्यमा वैखरी इत्यादि लिप्यक्षराणां वैखर्याम् एव समावेशः पश्यन्त्यां वा लिप्यक्षराणां वैखर्यां स्वामिपद वैखर्या भवति। वैखर्यां वैखर्यां पश्यन्त्यां न भवति। यद्यपि ध्वनिवर्णानां विस्फोटे मध्यमायां किञ्चित् आकृतिरायाति मध्यमायां पश्यन्त्यां कदापि न भवति। भवति चेत् तर्हि योगिनामपि गम्या अस्माकं गम्या न भवति। ये केचन ये संकेतानाम् एव तावत् तच्चापि साक्षात् तेषां शब्देन अन्वयः न भवति सर्वं सर्वार्थवाचकः अविधायकत्वेनैव तेषां जी तत् सर्वे सर्वार्थवाचकाः सर्वे सर्वार्थवाचकाः। अच्छा ये अत्र अनेन पंचदशी वेदांत पंचदशी इत्यस्य अपि उदाहरणं प्रस्तुतम्। अच्छा एवमपि बीजरूपस्य भूतवर्गस्य जडस्य कथं शब्दरूपत्वम् इति वाच्यं तत्रापि प्रथमबिन्दुकार्यत्वेन चिद्रूपत्वानुगमात् प्रत्येकं भूतेषु शब्दस्य भिन्नरूपस्य अनुभूयमानत्वात् च व्योमनि शब्दसत्त्वोपवर्णनं तु प्रसिद्धत्वात् नोपयुज्यते। तत्तु आकाशगुणः खलु। वायौ तु सन सन इति बीसी शब्दो वा श्रुतिगोचर एव। भूमौ कड़कटा शब्दः जले बुलबुल ध्वनिः और किमस्ति अग्निर्भुगुभुगायते अग्निर्भुगुभुगायते वायौ बीसी इति शब्दनम्। तत् एवमेव प्रत्येकं भूतेषु शब्दस्य भिन्नरूपस्य अनुभूयमानत्वात् तो अत्र येषां शब्दाः एतेषां भुग भुग बीसी कड़कड़ा और बुलबुलो इत्यादीनां रथघोषादिवत् शक्ति संबंधः स्वीकार्यः न वा। शक्ति संबंधः रथघोषादिवत् शक्ति संबंधः तु न भवितव्यः। नास्ति केवलम् आकाशः अन्यान् चतुर्षु एवं विधः आकाशः व्याप्नोति इत्येव प्रत्याययितुम् अस्य युक्तिमात्रम् एतत्। अव्यक्तस्य अनुकरणं भवति तत् अव्यक्तस्य ध्वनि अनुकरणम्। त्रिक्रियात्म शशिभानुमध्यगम्। अच्छा एतावता तदेव शिवत्वम्। अथ बाह्ये आकाशे शशिमंडल भानुमंडलयोर्मध्यगो अनलश्चरति तथा अध्यात्ममपि चिदाकाशे दृक्शक्तिरूप शशिमंडल व्याप्त्या इडायाः क्रियाशक्तिरूप भानुमंडल व्याप्तायाः पिंगलायाश्च मध्ये सुषुम्णान्तर् यदनलवत् सुधामचरति तदैव शिवतत्त्वम्। स्पष्टम्? यथा अथ बाह्ये आकाशे यथा बाह्ये अस्माभिः व्योमनि सूर्यमंडलं भानुमंडलम् इत्यादि अग्निमंडलं प्रतीयते अवलोक्यते तथा अध्यात्मम् अपि हृदये अर्थात योगिनः शरीरे अभ्यन्तरे शरीरे अपि शरीराभ्यन्तरे अपि दृक्शक्तिरूप शशिमंडल व्याप्त्या दृक्शक्तिरूप शशिमंडलं व्याप्नोति और इड़ा भवति वाम नासिकायां या नाड़ी भवति तस्य इड़ा इति पदवाच्यं। तत्र इड़ा क्रियाशक्तिरूप शशिमंडलं भवति और पिंगला भवति दक्ष नासापुटे यत्र तत्र वायुः तत्र प्रवहति प्राणः प्रवहति प्राणश्च द्वादश कलात्मकः मंडलेन संपृक्तः प्राणः और येषां मध्ये सुषुम्नायाम् अनलः चलति
अग्निः चलति, अग्निः दशतत्त्वात्मकः, दशमण्डलात्मकः, दशकलात्मकः अग्निमण्डलं सुषुम्नायां भवति। तेषां मण्डलत्रयाणामपि अत्र योजना भवति। इदानीं चिदाकाशभागद्वयकल्पनया प्रवृत्तम् आगमसिद्धान्तं मातृकर्तृक स्वप्रयोज्यक परमशिवकर्मकदर्शन प्रार्थनाभिषेण अंबिकां सम्भूत्य उपन्यस्यति। एवं भागद्वय कल्पना, ये भागत्रय कल्पना हुआ। अनलम आहत्य सूर्य चंद्र और अनल इति त्रिषु नाडीषु तत्तत् भावनया अंबिकां शिव कर्मक दर्शन, परम शिव कर्मक दर्शन प्रार्थना विषयेण अंबिकाम् उद्बोध्य संबोध्य उपन्यस्यति। दृक्क्रियात्म शशिभानुमध्यगं खेचरत्यनलवत् सुधाम यत्। दृक्क्रिया भवति वामनाड्यां इडायां भवति दृक्क्रियात्म शशिः, पिङ्गलायां भवति भानुः, द्वादशमण्डलात्मकः येषां मध्यगः खे चरति। मध्यम खे नाम सुषुम्ना नाड्यां अनलवत् सुधाम यत्। अनलवत् यः सुधाम सुष्ठुधाम इति यत्तदूर्ध्वशिखरे परनभः, अस्यापि ऊर्ध्वे अर्थात सुषुम्ना नाड्या अस्यापि उपरि परम नभः परमाकाशः तत्र दर्शय शिवं त्वमंबिके। हे अंबिके, त्वं सुषुम्ना नाड्याः अंतर्गते यः चिदाकाशः भवति, चित्ताकाशः, यत्र चित्ताकाशः स्थूलाकाशः सूक्ष्माकाशः चित्ताकाशः, ततोपि परे चिदाकाशे त्वं मां दर्शय। अर्थात स्वयं यत्नेन द्रष्टुं न शक्यते। भगवत्या यदि तत्र प्राप्यते तर्ह्येव भगवत्या एव यावत् तत्र प्राप्यते तत्र शिवस्य दर्शनं भवति। दर्शनं यत्र नाम स्वात्मा भेदेन विमर्शः। मायात्मतत्त्वे सदहं शिवोऽहम्। मायात्मतत्त्वे सदहं शिवोऽहम्, शक्त्यात्मतत्त्वे चिदहं शिवोऽहम्। शिवात्मतत्त्वे शक्त्यात्मतत्त्वे सदहं चिदहं शिवोऽहम्, शिवात्मतत्त्वे सुखदः शिवोऽहम्, अतः परं पूर्णमनुत्तरोऽहम्। एवं अनुत्तर पदे मां प्रापय इति अस्य अभिप्रायः, महाकविः अभिप्रायः। वैखरी प्रभृतिवाक्त्रयं परे मेयमानमिति कर्तृलक्षणम् उद्भवस्थितिलयात्मकं वपुः भूरिभेदमपरं स्मरन्ति ते। हे परात्मिक पराम्बा, हे पराम्ब, वैखरी प्रभृतिवाक्त्रयं मेयमानमिति कर्तृलक्षणम् उद्भवस्थितिलयात्मकं वपुः भूरिभेदमपरं स्मरन्ति ते। अपरम अन्ये केचन आचार्याः आगमेषु आगमाचार्याः ते इत्थम् अपरे इत्थं भूतमपि केचन रूपं स्मरन्ति यत् त्वं ये अत्र त्रैपुर सिद्धान्तपरोऽयं ग्रन्थः इत्यपि भङ्ग्या सूचितं भवति। वैखरी प्रभृति वैखरी मध्यमा पश्यन्ति वाक्त्रयं मेयमान और मेयमान मिति में लक्षणम् उद्भव स्थिति लयात्मकं, ये सृष्टि स्थिति लय कर्तृत्वम्। एवं इत्थं भूतं वपुः भूरिभेदम अपरं स्मरन्ति ते। इत्थं ये त्रिधात्मकाः तत्र गौरी मिमाय सलिलानि तक्षति एकपदी ऋग्वेदे वर्तते। द्विपदी त्रिपदी चतुर्पदी अष्टापदी सा नवपदी बभूवुषि सहस्राक्षरे परमे व्योमम्। परमे व्योमनि एकपदी या एकाक्षरा वाक् त्रिधा भेदभावं प्राप्य ततोपि नवधा भूत्वा और अनंत स्फुरत्तात्मिका
भवति तेनैव विश्वसृष्टिः जायते। अनेन द्विविधं वपुः शक्तेरुदयेन सविशेषं विश्वमूर्ति इत्येकं, शक्तेः प्रशान्ता च निर्विशेषम् अदृष्टरूपम् इति द्वितीयम्। अनेन देव्याः द्विधा परिणतिः प्राप्ता। एकास्तु स्वयं स्वमहिम्नि अवस्थिताः प्रशान्ता भगवती निर्विशेषम् अदृष्टरूपम्। तत्र दृग् मितिमानमेय विदुरा अवस्था भवति, अत एव तत्र दर्शनव्यापारः एव नास्ति। एकस्तु तादृशं रूपम्, अपरं रूपं शक्तेरुदयेन सविशेषं विश्वमूर्ति इत्येकम्। इदानीं शक्तिः सांद्रताम् आपद्यते। विमर्शशक्तिः यदानीं किं भवति, विकल्पादिभिः बहिर्मुखतया विश्वाकारेण प्रसरति, तद् विश्वमूर्तिम् इदानीं स्तौति 34तमे श्लोके। विश्वमूर्ति यददृष्टविग्रहं तत्प्रशान्तपदमैश्वरं वपुः, तत्र ते य उदयः कुलेशितं सृष्टिराश्रयति पंचवाहता। हे विश्वमूर्ति, हे कुलेशी, तव यत् दृष्टविग्रहं विश्वमूर्ति पुरा अस्माकं प्रोक्तं विश्वाद्याकारेण ज्ञातवस्फुरत्ता वर्तते, तत्प्रशान्तिपदमैश्वरं वपुः। एकः तु यत्र तव प्रशान्तिपदम् ऐश्वरं वपुः तव भवति, एकस्तु तादृशं तव स्वरूपं, तत्र ते य उदयः कुलेशितं सृष्टिराश्रयति पंचवाहता। ततः यः तव हे कुलेशी, कुलं शक्तिरित्याहु अकुलं शिव उच्यते, अर्थात कुलांतरवर्ती हे कुलेशी, कुलस्य ईश्वरी, ये तत्वादि यः यत् कुलं वर्तते तस्य शासनात् शास्त्रीत्वेन कुलेशी तं सृष्टिराश्रयति पंचवाहता। अपरेण वपुषा त्वं पंचसृष्टेः पंचवाहता। अत्र भंग्या उत्पत्ति स्थिति लय तिरोधान अनुग्रह इति पंचा भवन्ति, पंचवाहा इति भवन्ति, पंचप्राण रूपता इति वा अस्य अर्थः भवति। प्रतिविज्ञाहृदये सप्तसुते प्राक् संवित प्राणे परिणता पंचवाहता। वाह छेद इत्यत्र पंचधा वाह पंच प्राण रूपा आद्या सृष्टिः, पंच प्राणात्मिका सृष्टिः मन्यते। इस सामवेदेपि केनोपनिषद इत्यस्मिन् लिख्यते। केनोपनिषदस्य अपरः भाष्यः किमर्थ? प्रतिपदभाष्यं, पदभाष्यं वाक्यभाष्यं, पदभाष्यं भाष्यं। तत्र लिखितम् आत्मयाजी तु कुरुते अनेन मे प्राणाः संस्क्रियेत् इति भाष्ये लिखितं भगवता भाष्यकारेण। उपासना कर्म इत्यादिषु आत्मयाजी, यत् ये आत्मयाजी संभवतः कृतोपास्ते वेदान्ति न भविष्यन्ति। आत्मयाजी तु कुरुते अनेन मे प्राणाः संस्क्रियेत् इति। आत्मयाजिनः अत्र शक्तिरुदयमेन पंचप्राणरूपत एव सर्वतः प्राक् संविद परिणमति इत्यत्र मानं तु प्रत्यभिज्ञाहृदये 17 सूत्रे प्राक् संविद प्राणे परिणता इत्याप्तो वचनोद्धार एव। प्रतिविज्ञाहृदये मूलसूत्रे तु नास्ति। अस्ति वा? नास्ति। 17 सूत्रमित्युच्यते। सूत्रं तु नास्ति, मन्ये अस्यैव व्याख्यायां भविष्यति। क्षेमेन्द्रेण वाक्या अस्य व्याख्याकारः सूत्रकार एव तावत्। अथ साम्प्रतं यत् पराशक्तिरूपं महाकाली स्वरूपं तस्य विवर्तभूता विकाराः शिञ्जिकाख्याः वर्णमात्रकाः। शिञ्जिका किं भवति हो? शिञ्जिनी नाम ये मञ्जीरादीनां मञ्जीरं रणितं शिञ्जीरमणिमञ्जितं बालासुन्दर्याः मानसपूजायां शिञ्जिकाख्या वर्णमात्रायाः मातृकाः पयोधैर्विकारभूता विचय इव ताभिश्च वर्णमात्रकाभिः अवयवभूतैरारब्धमर्थपञ्चकं पृथिव्यप्तेजो वायुवाकाशरूपं भूतसूक्ष्मं तन्मात्रपदव्यवदेश्यं
ततश्च महाभूतोत्पादक्रमेण विविधानि स्थूलानि सूक्ष्माणि च शरीराणि भौतिकानि अन्यानि कार्याणि चैत्यागमकृतान्तम् आगम आगम कृतान्तं कृतान्तं पुरस्कृत्य महाकालीमम्बिकां स्तौति। या परा स्फुरति शक्तिरम्बिके तत्र हि त्वयि पयोधिवीचिवत् शिञ्जिकावयवकार्थपञ्चकं वर्तते विविधसूक्ष्मविग्रहम्। तो या तव पराशक्ति स्फुरति अर्थात मूलचक्रे येषां विश्रांति स्थानम् आद्यायाः क्रमे मूलाधारं भवति। मूलाधारे या परा स्फुरति पराशक्तिः स्फुरति तत्र हि त्वयि पयोधिवीचिवत्। तो त्वयि पराम्बिकायाः पयोधिवीचिवत् अर्थात समुद्रस्थानीयायाः परायाः मध्यमा पश्यन्ति मध्यमा वैखरी स्थानीयाः बीचयाः समुल्लसन्ति। तो संजिका अवयवाकार्थपञ्चकं ये पंच अवयवाः ये पंच अवयवाः विग्रहः अपि भवति व्याकरणेऽपि पंचधा अर्थः भवति। शिञ्जिका अवयवकार्थपञ्चकं वर्तते विविधसूक्ष्मविग्रहं। बहुधा विविधसूक्ष्मविग्रहं शिञ्जिका अवयव पंचार्थवान् अर्थोपेतः ये शिञ्जिका अवयव शिञ्जिकायाः ध्वनेः गुरो शिञ्जि अव्यक्ते शब्दे इति धातुः। शिञ्जिका नाम नादः भविष्यति। नादः साधकैः श्रूयते। ये लिखति टीकाकारः पयोधिवीचिवद् इत्यत्र पयोधौ वीचिभिस्तुल्यम् इति सप्तमी पुरुषात् सप्तमी तत्पुरुषात् तत्तुल्यार्थैः वतिः क्रियातुल्यत्वं च वर्तेत इत्येतत् क्रियापदमुपादाय उपपाद्यम्। शिञ्जिका अवयवकार्थपञ्चकम् इत्यत्र शिञ्जिका वर्णमातृका शिञ्जिकादिपदेन वर्णमातृका गृहीता। साकं कर्मधारयः अवयवा यस्य वर्णमातृका अवयवा यस्य इत्यर्थपञ्चकम् अन्यपदार्थम् आदाय षष्ट्यर्थे बहुव्रीहे कप् प्रत्यये कृते सति तदन्तस्य अर्थपञ्चकेन साकं कर्मधारयः। विविधसूक्ष्मविग्रहम् इत्यत्र विविधाः सूक्ष्मविग्रहाः यस्मात् इत्यर्थपञ्चकम् अन्यपदार्थम् आदाय पञ्चम्यर्थे बहुव्रीहि तत्रैवं सति एषा पदयोजना भवति। हे अम्बिके या पराशक्तिः अपरशक्तेः तद्विकाराणां च भूतभौतिकानाम् उपादानत्वेन सर्वत्र अनुगता स्फुरति तत्र पराशक्तिरूपायां त्वयि पयोधौ वीचिवत् विविधसूक्ष्मविग्रहं शिञ्जिका अवयवकार्थपञ्चकं वर्तते हि अत्र हि शब्दः शास्त्रप्रसिद्धिं विद्वत् अनुभवप्रसिद्धिं च अवद्योतयति। शब्दः नायाति। माइक म्यूट वर्तते। इदानीम् आगच्छति किम्? जी। अच्छा, तो शिञ्जिका अवयवार्थपञ्चकं वर्तते हि इति हि पदेन हि शब्देन शास्त्रप्रसिद्धिं विद्वत्प्रसिद्धिं च अवद्योतयति। स्पष्टम्? इदानीम् अग्रिमे श्लोके परा परापरा अपरा कालकर्षणी इत्येता भगवतः शक्त्या चतस्रः प्रधानीभूताः ताश्च प्रत्येकं त्रिधैव वर्तन्ते सृष्टे स्थितौ संहारे चेति द्वादश भवन्ति। एतासामेव षडद्वविरवर्णपदमन्त्रकलातत्त्वभुवनात्मकैर्विजृम्भणं प्रागुक्ताश्चतस्रः शक्तयो नित्यत्वविभुत्वाभ्यां देशकालपरिच्छेदतया अक्रमापि षडद्वरूपैर्जृम्भिताः क्रमबद्धं भवन्ति। किंच एता संविद्रूपा शक्तिः शक्तिमतोः अनतिरेकाद् इत्यागम सिद्धान्तं सूचयन् मातरं स्तौति। इतः परं ये बहु
भगवत्याः पराम्बिकायाः कालकर्षिणी नाम भगवती भवति। ये अशेष अच्छा। संपूर्णं काव्यं ग्रन्थः कालकर्षिण्या भगवत्या एव स्तुतिः। अच्छा। ये प्रातः रश्मिमाला मन्त्रेषु कालकर्षिण्या मनुः भवति न रामसलाई महाभागा, रामसलाई महाभागा। म्यूट म्यूट है आपका माइक रामसलाई जी। जी जी स्वामी पदा, जी स्वामी पदा। भगवती कालकर्षणी सुप्रातः। कालकर्षिण्याः जी तत्र जी। कति मन्त्रा भवन्ति? संसृष्टिनित्ये तत्राहत संसृष्टिनित्ये स्वाहा हंसतिपूर्णेन, संसृष्टिनित्ये नमः हंसतिपूर्णे, संसृष्टिनित्ये स्वाहा हंसतिपूर्णे नमः रम महासंहारिणी कृषे कृषे चंडकाल फट चंडकाली फट रंग स्प्रिंग महानाख्ये अनंत भास्करी अनंत भास्वरी रम सृष्टिनित्ये नमः हंसतिपूर्णे सं सृष्टिनित्ये अष्टौ नमः सन्ति। रंग स्प्रिंग महाचंडी योगेश्वरी। कति भवन्ति? आहत्य 9 भवन्ति, 12 वा? अहं गणनं करोमि पुस्तकं नीत्वा मैं कृतानास्मि पद। भवतु नाम। तो ये कालकर्षिणी भगवती कपालशूलधारिणी स्तुवे त्वदीय दूतिका इति एक दूती तत्रापि वर्तते। प्रशस्तपुरुषाकृतिः भवतु कालसङ्कर्षिणी। कालसङ्कर्षिणी भगवती हस्ते शूलं शूलं दधाति। द्वादश द्वादश भवन्ति, द्वादश 12 भवन्ति। द्वादश एकस्मिन् परा एकः कण्टकः परा भवति, अपरे परापरा, तृतीये अपरा। ये त्रिशूले ये त्रिशूलम् इति इच्छादिशक्तिशूलाम्बुजमूलां मूलकुण्डली रूपां नित्यामप्यणुरूपां महतो मयीयसीं नौमि इति परा स्तवने। तो तत्र त्रिशूलं किं भवति? तस्य एकस्मिन् कण्टके परा भवति, द्वितीयः परापरा, तृतीये अपरा भवति। आहत्य त्रिशूलं कालकर्षिण्याः कालकर्षिणी भगवत्याः रूपं मन्यते। तो कालकर्षिणी मनोः अपि द्वादश मंत्रात्मिका भवति। तो एतेषाम् एकैकस्य मन्त्रस्य अत्र व्याख्या क्रियते अग्रिमेषु। इति द्वादशारणो मनुः द्वादशारणो मनुः त्वन्मुखं त्रिपदनेत्रिभात्मकं शक्तिवृन्दमिह तुर्यथागमं यद् यथागमं द्वादशक्रमपदं पदादिभिः जृम्भितं जगति तच्चतुस्त्रिकैः। हे त्रिपथनेत्री मात्र मानमेय इत्यादि पथत्रेषु यत्र नेत्र दृक्शक्तेः प्रसरः भवति और इच्छा प्रकाशात्मिका प्रकाभात्मकं शक्तिवृन्दमिह तुरीयधामकं द्वादशक्रमपदं पदादिभिः जृम्भितं जगति तच्चतुर्थकैः चतुस्त्रिकैः त्रिः कृत्वा त्रिस्त्रीणां यत् चतुर्धा यत् भेदः भवति चतुरात्मकं भवति त्रिकं तस्य तम् अहं जृम्भितं जगति चतुस्त्रिके। हे त्रिपदनेत्री त्रयाणां पथां समाहारस्त्रिपदं मानमेयमिति लक्षणं नेत्रं यस्या सा तथा भूता सम्बोधनं मानमेयमितीनां नेतृत्वं च 37 श्लोके अनुपदमेव वक्ष्यते। च यथागमम् आगमशास्त्रानुसारेण वर्णितम्। इह जगति त्वन्मुखं त्वदादिकं पराप्रभृतिकं भात्मकं संविदरूपम् शक्तिवृन्दं परादिकालकर्षिण्यन्ते शक्तिचतुष्टयम् अस्ति। परा परापरा परा अपरा परा परापरा अपरा और कालकर्षिणी एतन् आहत्य शक्तिचतुष्टयं भवति। तत् स्वयं नित्यत्व विभुत्वाभ्याम् अक्रमविक्रमपदं कालकर्तृकस्य देशकर्तृकस्य च क्रमस्य परापरत्वलक्षणस्य पदमाश्रयो भवति। किंच जगत एतावत् ये स्पष्टं भवति न वा? जी जी जी। कालकर्षिणी विद्या मनसि निधातव्यं, तत् सर्वं स्पष्टतरं भविष्यति। जी।
किंच जगति चतुस्त्रिकैः चतुस्रीणां शक्तीनां प्रागुक्तानां सृष्टिति संहार भेदेन प्रत्येकैकं भेदत्रिकैकजृंवितं सद् द्वादश भवन्ति। पराशक्तिचतुष्टयस्य प्रत्येकं भेदत्रेण द्वादशविधत्वं च सनामग्राहं प्रपञ्चितं तन्त्रसारे चतुर्थे आनिके शाक्तोपायप्रकरणे इति तत एव द्रष्टव्यम् इति। अथ साम्प्रतम् इडा पिंगला सुषुम्ना नाड़ी रूप धामत्रयगताः सोमसूर्यदहना मानमेयमिति रूपा पराशक्ति रूपेण पराशक्तेश्च त्रीणि रूपेण रूपस्य पराशक्ति रूपस्य पराशक्तेः त्रीणि नेत्राणि भवन्ति। किञ्चेति आगमोक्तेन द्वादश राशि राजिचक्र विधानेन भेदितैः षोडशमीश्वरैः शिवपरैः शिवरूपैः यथास्थानं संसृष्टैर्लक्षिता उपलक्षिता सहिता इति यावत्। ये नेत्रचक्रेश्वरी इति अस्माभिः ये यथा मातृका चक्र भवति मातृचक्रेश्वरी श्रूयते सर्वेभ्यः? जी जी जी। यथा मातृचक्रेश्वरी भवति तथैव ग्रहचक्रेश्वरी, रत्नचक्रेश्वरी, कालचक्रेश्वरी और तत्वचक्रेश्वरी, मूर्तिचक्रेश्वरी, दृक्चक्रेश्वरी और किं भवति दिक्चक्रेश्वरी इत्यादि विधौ रुद्रचक्रेश्वरी भवति। तथैव एकः मूर्तिचक्रेश्वरी अपि भवति। मूर्तिचक्रेश्वर्याम् एतेषाम् एकैकस्य मात्र मानमेयचक्रस्य सोमसूर्यदहनादीनां तत्तत् 16 स्वराः 12 कलाः और अग्नेः 10 कलाः इत्यादि रीत्या अपि अस्य चिन्तनं क्रियते। मानमेयमिति नेत्रलक्षणाः सोमसूर्यदहनास्त्रिधामगाः राशिराजि विधिभञ्जितैः ईश्वरैः लक्षितास्तव हि विप्रुषो अंबिके। हे अंबिके, मानमेयमिति नेत्रत्रयलक्षणा मानमेत रूपाणि नेत्राणि लक्षणं येषां ते तथा भूता त्रिधामगा इडा पिंगला सुषुम्ना रूप धामत्रयगताः सोमसूर्यदहना राशिराजि विधिभञ्जितैः द्वादश राशीनां या राजिः पंक्तिः तत्संबंधी यश्चक्रविधिः तेन भञ्जितैः भेदितैः शिवरूपैः षोडशभीश्वरैर्लक्षिता उपलक्षिता सहिता इति यावत्। ये तव पयोधिकल्पायाः व्यञ्जनरूपायाः विप्रुषस्तद्रूपा हि अत्र हि शब्द आगमशास्त्र प्रसिद्धौ। विप्रुटपि विप्रुषा विप्रुटपि भवति सीकरैव। सीकरः विप्रुट् नाम आवाज नहीं आ रही है राम सुधीर जी? नहीं आ रही ना? नहीं, आपकी विप्रुट विप्रुट जो कह रहे थे। विप्र विप्रुषा विप्रुट विप्रुषः एकम् विप्रुषः विप्रुषः इत्यस्य ये अर्थः तव सीकर एव तावत् किञ्चित् कणमात्रं कणिका अत्यल्पं जी। तव सकृतधन विधूता कर्ण पीयूष विप्रुट भागवते वर्तते। अच्छा अच्छा सकृतधन विधूता कर्ण पीयूष विप्रुट सपदि ग्रह कुटुंबम दीनमुत्सृज्य दीनाः जी बहव इव विहंगाः भिक्षुचर्यां चरन्ति। सकृतधन विधूता ये अस्मिन् वर्तते वृत्रासुर स्तुति इत्यस्मिन्। वियोगशीला किं वियोगः किं? नैव विप्रुट् नाम अतीव सूक्ष्म कणिका। अच्छा। लीला कर्ण पीयूष विप्रुट कर्ण पीयूष विप्रुट सकृतधन विधूता द्वंद्व धर्मान् विहाय सपदि गृह कुटुंबान् दीनमुत्सृज्य दीनाः बहव इव विहंगाः भिक्षुचर्यां चरन्ति। विप्रुट ईषत् पयोधिकल्पाया ते तव पयोधिकल्पायाः व्यञ्जनरूपायाः विप्रुषा तद्रूपा हि यत् किमपि
तव वागाम्बुनिधेरम्ब बुधुबुधीभूतं नु तत्। मया मया एकः श्लोकः निर्मितः, बहुकाल पूर्वं लिखितः आसीत्। जी। यदुच्यते यदुच्यते उच्यते यद् यद् यदुक्तम् उच्यते यच्च वक्तव्यम् अवशिष्यते तव वागाम्बुनिधेरम्ब बुधुबुधीभूतं नु तत्। दुक्तं सर्वेभ्यः एकलेन मया एव नहि, अनादिकालं यावत् कालम् आरभ्य जनाः वक्तुं समारभन् तदानीं पर्यन्तं यदुक्तं यच्च इदानीं जनेभ्यः उच्यते सर्वेभ्यः ये केचन अभिव्यक्तौ समर्थाः सन्ति अग्रे च यद् वक्ष्यन्ति तत्सर्वं तव वागाम्बुनिधेरम्ब बुधुबुधीभूतं नु तत्। विप्रुषः तद्रूपा ही शब्दागमशास्त्र प्रसिद्धौ विभक्ते स्वरव्यंजनैश्च राशिचक्र विधानं प्रपंचसारे चतुर्थपटले प्रपंचितम्। प्रपंचसारे ये स्वयमेव ऊहनीयम्। स्वरेण व्यंजनेन राशिचक्र विधानम् एकस्तु अस्माकं न्यासे भवति। राशिन्यासः मेषादीनां तत् केनचित् स्मर्यते? षोडान्यासे, लघुषोडान्यासे। अस्ति तत् लघुषोडान्यासे स एव ह्याप्यभिप्रेतम्। इदानीं शरीरद्वयतत्त्वोपलब्धाधारात् मूलचक्रात् उदयमानोऽपि स्वरो दुर्भेदमनाहतचक्रं प्राप्य तत्र विषयबोधो भयरूपतयोपलक्ष्यते। यतो दृग्रूपायाः संविदो मूलाधारस्थायाः विमर्शो वेदान्तिभिर्विवर्त इति व्यवह्रियते। अत्र वेदान्तिभिरेव एकः अलङ्कार सर्वस्वं केन लिखितं? मोहित मिश्रा जी। दंडीय भावांत्य जी सर। अलंकार सर्वस्वं कस्य कृते रुयक इति नामधेयेन केनचित् लिखितं। रुयक अलंकार सर्वस्वं यत् कश्चित् तस्य मंगलश्लोके मंगलाचरणे पश्यन्ति मध्यमा इत्यादीनां परायाः विवर्तत्वेन तत्र उल्लिखितम्। परावाक् एव मध्यमा पश्यन्ति मध्यमा वैखर्यादि आकारेण विवर्तते। तत् विवर्तते अर्थभावेन, वाग् अर्थभावेन विवर्तते इति भर्तृहरिणा प्रोक्तं। तत्र अलङ्कार सर्वस्य मङ्गलाचरणे परावाक् एव पश्यन्त्यादिरूपेण विवर्तते इति लिखितं। विवर्तः अत्र नाम विवर्तः अस्मिन् प्रसङ्गे तत्त्वतो अन्यथा परिणामः, अतत्त्वतो अन्यथा परिणामः वा? अतत्त्वतो अन्यथा परिणामः भवितव्यः। कथं? यतो हि परावाक् स्वतः न विवर्तते। परावाचि विकारः न आयाति। परा अधिष्ठानत्वात् परमेश्वरेण अविनाभावभूता परावाक् यथावत् तिष्ठति, किन्तु पश्यन्ति मध्यमादिदशासु अस्य विवर्तः भवति, परिणामः न भवति। अत्र केवलं वेदान्तिमतम् एव अनेन उपस्थापितं। मूलाधारस्थाया विमर्शो वेदान्तिभिर्विवर्त इति व्यवह्रियते। संविदरूपशिवाद्वैतात्मकशक्तितत्त्वविमर्शरूपम्। अतः स्वरस्य वाचकस्य विश्वमूलस्य यथागमं प्रमाणाः शिवात्मिकां शिवशक्तिम् आद्यां पराम्बां स्तौति। आहते तरुदुत्तराश्रय तत्पदादुदयते शिवात्मिके अद्वयाद्विषयचित् प्रधातनु दृग्विमर्श इह वाचकस्वर। आहते अनाहते, आहते तदितर तद आहत इतरः अनाहतः। आहते आहतेतर उरुत्तर आहतेतर इतरत् उरुत्तर उत्तराश्रयः
तस्य तस्य उत्तराश्रयः अनाहतचक्रस्य उत्तरस्य यः आश्रयः उपलब्धिस्थानं यद्वा आश्रयस्थानं त्वत्पदादुदयते शिवाम्बिके। त्वत्पदात् तव विमर्शपदात् सः उदयते उद्गच्छति यद्वा तस्य उदयः भवति। अद्वयाद् विषयचित् प्रथा तनुः दृग्विमर्शय्य वाचकस्वरः। संविदो विमर्श अतएव विषयचित् प्रथा तनुः प्रथमान विषय बोधो भयरूपः अद्वयात् शिवशक्ति सामरस्य रूपा अद्वय तत्वोपलब्धिये आधारात् तत्पदात् मूलाधार चक्रात् उदयते स एव वाचको अर्थावभासक इति योजना। स एव वाचकः अर्थावभासकः। यतो हि उदयते अत्र अनाहत चक्रे भवति कस्य मध्यमायाः स्थानं पश्यन्त्याः वा अनाहत चक्रे पश्यन्ती भवति मध्यमा वा भवति मध्यमायां वाच्यवाचकभेदः ईषत् पार्थक्यं भजति। अतएव उक्तं तनुदृग्विमर्श इह वाचकस्वरः। जन्यो वैखर्यावाचको व्यञ्जको वैखरः सस्वरः वाचकस्वरः। स्वं कर्णविवरम् वैखरः विप्रकर्ष वैखरः वैखर्यां वाचो व्यञ्जको वैखरः। अच्छे मूलचक्राद् उदयते स एव वाचको अर्थावभासक इति योजना। अस्य विग्रहः सम्यक् ज्ञातम्। वैखर इत्यस्य इह वाचकस्वरः अर्थात् वैखरः वाचको अर्थावभासकः। वैखरः परश्रवणग्राह्यः। खम् आकाशं राति प्राप्नोति ध्वनिः विशिष्टाक्षरः परश्रवणयोग्यः एवं विवेच्यते। कर्णविवरवर्ति नभो रूप श्रोत्रेन्द्रियं राति गच्छति तद् जन्यज्ञान विषयो भवति इति व्युत्पत्तेः वैखरः स च श्रोत्रेण गृह्यते। उत्तरस्तु अनाहतः संविद रूप परावाग विमर्श रूपत्वात् संविदुपलक्ष्य संविदमयः प्राक्तन शब्द अनाहतः नाम ये करण स्थान प्रयत्न इत्यादि नैरपेक्षे नैव अनाहतः स्वरसतोपि यद्दुद्यैति सदैव नदति तस्य अनाहत इति नाम। ओम इत्यंतर नदति नियतं यः प्रति प्राणि शब्दः वाणी यस्मात् प्रसरति परा शब्दतनमात्र गर्भः प्राणापानौ वहति च समौ यो मिथो ग्राससक्तो देहस्तन्तं सपदि परमादित्यमाद्यं प्रपद्ये। अत्र अनाहतः संविदरूप परावाक् विमर्श रूपत्वात् संविदुपलक्ष्य संविदमयः प्राक्तन शब्दानुभवजन्यवासना वासितो मनसा गृह्यता इति आहत शब्दाभिव्यङ्ग्यत्वेन आहत शब्दरूपत्वेन वा वैखरी रूपतया। अत्र आहत इत्यस्य वैखरी इति पर्यायः कृतम्। आहत इति वैखरी इति उच्चारण करणादि प्रयत्नात् पूर्वकं यस्य उच्चारणं भवति तस्य वैखरी इति नामधेयः। तस्य शब्दस्य विमर्शोपादानत्वेन च परावाग्रूपतया स्फुरन्तीं परसंविदरूपामम्बां साम्प्रतं स्तौति। वैखरीम् उक्त्वा जी किंचित् विलम्बः न जातः। मया अनुमतिः प्रार्थ्यते। शोभनं श्वः करिष्यामः। इतः परं श्वः उपधाम करणप्रयत्नजो इत्यस्मात् अग्रे श्वः भविष्यति। ओम कस्मादम्ब विलम्बसे गुरुकृपां केनापि रूपेण मे जिह्वाग्रे वस सन्निधे हृदयं वाग्देवी तन्निर्यान्तु ममास्य कुञ्जकुहराद्धारादिभूषा तिरस्कारिण्यो रसपूरबन्धुरतया चेतो हरन्त्यो गिरा।
महातश्री त्रिपुरे परात्परतरे देवी त्रिलोकी महासौन्दर्यार्णवमन्थनोद्भवसुधा प्राचुर्यवर्णोज्ज्वलाम् उद्यदभानुसहस्रनूतनवपु नूतन जपा पुष्पप्रभं ते वपुः स्वान्ते मे स्फुरतु त्रिकोण निलयं ज्योतिर्मयं वाङ्मयम्। जय भगवान। नारायण नारायण दादा पुरुषा प्रणाम, टीचर प्रणाम। नारायण। ओम स्वस्ति।